ग्रीवाय दशमि कण्ठाय नमः कपद्रिमे च वृक्षकेशाय च नमः सहस्राक्षाय च कदन्वने च नमः गिरिशाय च शिवभिष्टाय च नमः मेघस्तमाय जेष्ठमते च नमः रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः वृद्धाय च संवृद्धने च नमः अग्र्याय च प्रथमाय च नमः मानो महान्त मुदमानो अद्भगम्मान भुक्षंत मुदमान भुक्षंत
Amen.